तर्हि प्रार्थनां करोतु कृपया। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम। नमः सर्वेभ्यः। तर्हि बहुकालात् वयं न मिलितवन्तः। प्रायः अस्माकं यस्य पठनं प्रचलन् अस्ति तस्य विषये सर्वे स्मरन्ति इति मत्वा अग्रे सरेम। तर्हि अत्र स्क्रीन् शेर् करोमि एकनिमिषम्। Another question. You have resumed traveling? Not yet. भवेत्। मम स्क्रीन् दृश्यते वा सर्वैः? अस्तु। न दृश्यते वा? इदानीं अस्तु। तर्हि अस्माकम् अग्रिमः अध्यायः अस्ति षष्ठी विभक्तिः इति। एतावत्पर्यन्तं प्रथमा द्वितीया तृतीया चतुर्थी पञ्चमी इत्येतासां विभक्तीनां पठनं जातम्। अग्रिमा विभक्तिः षष्ठी विभक्तिः। तस्य विषये किञ्चित् वैशिष्ट्यम् अस्ति। पठेम अग्रे। तस्मात् पूर्वं कश्चन प्रश्नः अस्ति चेत् चर्चयिष्यामः, नो चेत् अग्रे सरेम अग्रे। अस्ति वा प्रश्नः? नास्ति। सरेम। अस्तु। तर्हि गुरुमहोदय भवानेव पठतु। षष्ठी द्विधा शेषषष्ठी कारकषष्ठी च इति। शेषषष्ठी एव सम्बन्धसामान्ये षष्ठी इति उच्यते। केषाञ्चन कृदन्तानां योगे कर्तरि कर्मणि च षष्ठी विहिता, सा कारकषष्ठी इति उच्यते। षष्ठ्याः कारकत्वं नास्ति इत्यस्य शेषषष्ठ्याः कारकत्वं नास्ति इति आशयः। अतः षष्ठ्याः कारकत्वं नास्ति इति प्रायोवादमात्रम्। तर्हि अत्र भवन्तः प्रायः स्मरन्ति कारकम् इत्यस्य विषयस्य यदा अस्माभिः आरम्भं कृतं तदा एव कति कारकाणि सन्ति इत्यस्य विषये चर्चा जाता। तत्र यदि सर्वे चित्रं स्मरन्ति चेत् तत्र उदाहरणमस्ति खलु। अयोध्यायाः राजा धेनुं हस्तेन निर्धनाय गोष्ठात् गङ्गातीरे ददाति इति अस्माकं यत् कारकं पुस्तकमस्ति तस्य पृष्ठभागे अपि तत् विवरणमस्ति खलु। सर्वे स्मरन्ति वा यद्वदन् अस्मि अहं तत्? तर्हि तत्र अयोध्यायाः राजा इति अस्ति खलु उपरितनभागे। तर्हि तत्र किं किम् अस्ति? ददाति इति क्रिया। कः ददाति? राजा। किं ददाति? धेनुं। केन? हस्तेन। कस्मै? निर्धनाय। कस्मात्? गोष्ठात्। कुत्र? गङ्गातीरे। इत्यादि प्रश्नान् पृष्ट्वा प्रत्येकस्य प्रश्नस्य उत्तरं प्राप्त्वा किं पदं किं कारकम् इति वयं चिन्तयितुं शक्नुमः खलु। तर्हि अयोध्यायाः राजा इति यदि राज्ञः विषये चिन्तयामः तर्हि कस्य राजा इति प्रश्नः उदेति। तर्हि अत्र क्रियायाः विषये अयोध्यायाः कश्चन प्रत्यक्षसम्बन्धः नास्ति इति वयं जानीमः। तर्हि षष्ठी विभक्तिः तु अस्ति, किन्तु षष्ठी कारकम् अस्ति वा न वा इति प्रश्नः। स्पष्टं वा? क्रियापदेन या क्रिया सूचिता अस्ति तां क्रियां चिन्तयित्वा तस्य क्रियायाः विषये वयं बहु किञ्चित् प्रष्टुं शक्नुमः। सा क्रिया कः करोति, तस्य क्रियायाः आश्रयः कः, फलस्य आश्रयः कः, कर्म किं, तत्र करणं किम्, एतादृशः प्रश्नाः भवन्ति तत्र। तर्हि
अयोध्यायाः राजा इत्यत्र साक्षात् दानक्रियाया भवति तस्य च अयोध्यायाः च सम्बन्धः नास्ति इति वयं जानीमः खलु। तर्हि कारकत्वम् अस्ति वा न वा इति प्रश्नः उदेति। तर्हि तत्र वयं किं चिन्तितवन्तः, षष्ठीकारकं नास्ति इति आरम्भे वयं प्रायः स्थूलतया अस्माकं चिन्तनं जातं। स्मरन्ति वा सर्वे? आम्। अस्तु, तर्हि अत्र किम् उक्तमस्ति, षष्ठी द्विधा, शेषषष्ठी कारकषष्ठी इति द्विधा षष्ठी। शेषषष्ठी इति किञ्चित् परिभाषापदम् इति चिन्तयामः। परिभाषा इत्युक्ते मेटा टर्म्, डेफिनेशन्, रैट्। शेषषष्ठी, तर्हि शेषषष्ठी एव सम्बन्धसामान्ये षष्ठी इति उच्यते। इत्युक्ते सम्बन्धषष्ठी इति अस्माकं लौकिकभाषायां यः प्रयोगः जायते तस्यैव शेषषष्ठी इत्यपि अपरं नाम अस्ति। सम्बन्धषष्ठी इति प्रायः वयं जानीमः, यत्र कुत्रचित् सम्बन्धस्य उपयोगः भवति तत्र षष्ठीविभक्तेः उपयोगं भवति इति। यथा कस्य राजा, कस्याः राजा अयोध्याः राजा, कस्य गृहं मम गृहम्, एतादृशः सम्बन्धषष्ठी इति वयं जानीमः। किन्तु अत्र अन्यः एकः विषयः अस्ति। तृतीयवाक्ये अत्र तस्य परिचयः अत्र भवति। केषाञ्चन कृदन्तानां योगे कर्तरि कर्मणि च षष्ठी विहिता इति वाक्यमस्ति। अस्य कः अर्थः इत्युक्ते केषाञ्चन कृदन्तानां योगे। कृदन्तम् इत्युक्ते किं वयं जानीमः, यथा कृदन्तरूपाणि सन्ति क्त प्रत्यान्त, क्तवतु, शत्रु, शान च, एतादृशः बहवः कृदन्त प्रत्ययाः सन्ति, प्रायः 200 तेषु केषाञ्चन एव सामान्यतया प्रयोगः भवति। तर्हि तस्य विषये इदानीमेव चिन्ता मास्तु, किन्तु कृदन्त प्रत्ययाः सन्ति इति वयं जानीमः। तत्र च केषाञ्चन कृदन्तानां योगे कर्तरि प्रयोगे कर्मणि प्रयोगे च षष्ठी विहिता भवति। तर्हि अत्र सा षष्ठी कारकषष्ठी इति उच्यते। उदाहरणं दृष्ट्वा तस्य स्पष्टता जायते, किन्तु अत्र केवलं कश्चन भेदः अस्ति। शेषषष्ठी इत्युक्ते सम्बन्धषष्ठी, कारकषष्ठी इत्युक्ते कुत्रचित् या क्रिया भवति तां क्रियामनुसृत्य प्रश्नं पृष्ट्वा कारकत्वं भवति कस्यचित् पदस्य, तस्य पदस्य षष्ठी विभक्तिः। तर्हि कारकषष्ठी इति किञ्चित् अस्ति, कारकषष्ठी नास्ति इति न इति विषयः अत्र। एतादृशी अस्माकं शैली खलु। आरम्भे वदामः किञ्चित् नास्ति इति, तदनन्तरं वदामः तथा न अस्ति इति। तावदेव अत्रापि, तथा एव अत्रापि। षष्ठ्याः कारकत्वं नास्ति इत्यस्य शेषषष्ठ्याः कारकत्वं नास्ति इति आशयः। उदाहरणार्थम् अयोध्यायाः राजा इत्यत्र अयोध्यापदस्य षष्ठी कारकत्वं नास्ति इत्येव विषयः। किन्तु अन्यत्र कुत्रचित् कारकषष्ठी अपि अस्ति। कुत्र अस्ति इति वयं द्रक्ष्यामः। एतावत्पर्यन्तं प्रायतः विषयः उदाहरणं दृष्ट्वा अग्रे स्पष्टं भवति। किन्तु सम्बन्धषष्ठी इति किञ्चित् अस्ति यस्य साधारणतया प्रयोगः भवति, तत्र कारकं नास्ति इत्येव वयं ज्ञात्वा अग्रे सरेम। तर्हि सम्बन्धषष्ठेः उदाहरणानि अत्र दत्तानि। तर्हि गुरुमहोदय पठतु अग्रे। प्राज्ञः पुरुषः दशरथस्य पुत्रः वृक्षस्य पर्णं षष्ठी शेषे कारक प्रातिपदिकार्थ व्यतिरिक्तः स्वस्वामी भावादि संबंधः शेषः तत्र षष्ठी स्यात्। अयं भावः शेषो नाम उक्तादन्यः शेषः। कानि तर्हि उक्तानि? कर्मकर्तृकर्ण पादानाधिकरणानि उक्तानि। प्रातिपदिकार्थश्च उक्तः। कथम एषः अर्थः लब्धः? षष्ठी शेषे इति सूत्रात् पूर्वं कर्मणि द्वितीया इत्यारभ्य प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इत्यन्तं षट् कारकाणि
प्रातिपदिकार्थश्च अष्टाध्याय्यां पूर्वम् उक्तः। अतः शेषो नाम उक्तात् अन्यः। कस्तर्हि एतेभ्यः षड्भ्यः कारकेभ्यः प्रातिपदिकार्थाच्च अतिरिक्तः अस्ति इति चेत् स्वस्वामिभावः जन्यजनकभावः अवय अवयव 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 अभिभावः इत्यादयः एवं च कर्मादिकारकेषु द्वितीयादयः वर्तन्ते। प्रातिपदिकार्थे च प्रथमा भवति। स्वस्वामिभावादि संबंधे षष्ठी स्यात् इति पर्यवसनः अर्थः, यथा राज्ञः पुरुषः। अस्तु, तर्हि शनैः शनैः पठेम। अत्र बहु किञ्चित् उक्तमस्ति खलु। तर्हि प्रथमं किमस्ति? राज्ञः पुरुषः। अस्य अर्थः स्पष्टः खलु। कश्चन राजा, कश्चन पुरुषः। सः पुरुषः कीदृशः इत्युक्ते राज्ञः पुरुषः इति तस्य अर्थः। महाराजस्य पुरुषः तर्हि राजा इत्यस्य राज्ञः भवति खलु। षष्ठी एकवचनरूपम्। पुत्रः, कस्य पुत्रः? दशरथस्य पुत्रः। पर्णं, कस्य पर्णं? वृक्षस्य पर्णं। तर्हि एतेषां वाक्यानाम् अर्थबोधः तु सुलभतया एव जायते इति मन्ये। तत्र सूत्रमस्ति षष्ठी शेषे इति सूत्रम्। द्वितीयाध्यायस्य तृतीयपादस्य 50तमं सूत्रम् एतत् खलु। तर्हि अत्र कः अर्थः? तर्हि कारक प्रातिपदिकार्थ व्यतिरिक्तः स्वस्वामी भावादि संबंधः शेषः इति उक्तमस्ति। शेषः इत्युक्ते किं जानाति वा सर्वे? अवशिष्टम्। रिमेनिंग, अवशिष्टं, शेष इति सर्वे जानन्ति खलु। अवशिष्टं। तर्हि शेषः, तर्हि कुत्र शेषः, कस्मात् शेषः इति चिन्तयामः चेत् कारक प्रातिपदिकार्थ व्यतिरिक्तः। तर्हि अस्माभिः कारकानि पठितानि, प्रातिपदिकार्थ इत्यपि पठितमस्ति। तर्हि कारक प्रातिपदिकार्थ व्यतिरिक्तः शेषः यत्किमपि अस्ति तत्र षष्ठी भवतु इति सूत्रं वदति। तत्र षष्ठी स्यात्। तर्हि किं नाम शेष इत्युक्ते कारक प्रातिपदिकार्थ व्यतिरिक्तः किमस्ति, यः शेषः भवति इति प्रश्ने सति स्वस्वामी भावादि संबंधः शेषः इति उक्तमस्ति। तर्हि अत्र एकैकं वाक्यं पठेम। प्रश्नः अस्ति चेत् पृच्छन्तु कृपया। अयं भावः इत्युक्ते अस्य कः अर्थः? शेषो नाम उक्ताद् अन्यः शेषः। उक्तात् अन्यः शेषः, यत्किमपि एतावत् पर्यन्तम् उक्तमस्ति तस्मात् अन्यः, उक्ताद् अन्यः इत्युक्ते एतस्मात् सूत्रात् पूर्वं यानि कानि सूत्राणि सन्ति कारकविषये, तैः सूत्रैः यत् उक्तमस्ति तस्मात् अन्यः शेषः इति शेषः नाम। स्पष्टम्? कश्चन वदतु स्पष्टं वा न वा? स्पष्टम्। अन्ये अपि वदतु। प्रश्नः नास्ति? अस्तु। तर्हि कानि तर्हि उक्तानि इति प्रश्नः। तर्हि एतस्मात् सूत्रात् पूर्वं किं किम् उक्तमस्ति इति प्रश्नः। कानि तर्हि उक्तानि? कर्म कर्तृ करण संप्रदान अपादान अधिकरणानि उक्तानि खलु। एतावत् पर्यन्तं कर्मकारकं, कर्तृकारकं, करणं, संप्रदानम्, अपादानम्, अधिकरणम् इत्येतेषां कारकानां विषये उक्तम् अस्ति इति वयं जानीमः। एतावत् पर्यन्तम् अस्माभिः पठितं च। प्रातिपदिकार्थश्च उक्तः। प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इति सूत्रमस्ति खलु, अस्माभिः पठितमस्ति। कथम् एषः अर्थः लब्धः? षष्ठी शेषे इति सूत्रात् पूर्वं कर्मणि द्वितीयं सूत्रम् इत्यत्र आरभ्य प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा एतत् सूत्रं पर्यन्तम् इत्यन्तं षट् कारकाणि प्रातिपदिकार्थश्च अष्टाध्याय्यां पूर्वम् उक्तः इति स्पष्टम् एतावत् पर्यन्तम्। अतः शेषः नाम उक्तात् अन्यः। कः तर्हि एतेभ्यः षड्भ्यः कारकेभ्यः
प्रातिपदिकार्थात् च अतिरिक्तः अस्ति इति प्रश्नः उदेति। तर्हि किम् उक्तं? तर्हि एतावत्पर्यन्तं क्रियायाः कीदृशाः अन्वयाः भवितुम् अर्हन्ति इति उक्तमस्ति। इत्युक्ते किं? कस्मिंश्चित् अपि वाक्ये क्रियापदं तु अस्ति एव, तेन क्रियापदेन काचित् क्रिया सूचिता भवति, तां क्रियाम् अनुसृत्य वयं तत्र कुत्र अस्ति अत्र षड्कारकाणि, अत्र कर्म किं, कर्ता कः, करणं किम्, एतत् सर्वं जानीमः। तर्हि एतेभ्यः षड्भ्यः कारकेभ्यः प्रातिपदिकार्थात् च अतिरिक्तः अस्ति, किम् अस्ति इति प्रश्नः उदेति। तर्हि किम् अस्ति इत्युक्ते इति चेत् किं किं भवितुम् अर्हति इति अत्र उक्तमस्ति। इत्यादयः अत्र उदाहरणानि दत्तानि। स्वस्वामी भावः। स्वस्वामी भाव इत्युक्ते किम्? कश्चन स्वामी, तस्य किञ्चित् एतत् मम अस्ति इति भावः अस्ति, स्वत्वं भावः अस्ति कस्यचित् विषये। उदाहरणार्थम् एषा लेखनी, एषा लेखनी मम लेखनी। अत्र अहं स्वामी, मम लेखनी, अत्र लेखनीं प्रति मम स्वत्वभावः अस्ति इत्येव विषयः खलु। एषा लेखनी, एतां लेखनीं प्रति मम, एषा लेखनी मम अस्ति इति स्वत्वभावः अस्ति। कस्य? मम। तर्हि अत्र अहं स्वामी, एतद् स्वं पदार्थम् इति अहं चिन्तयामि। तर्हि एतादृशः भावः स्वस्वामी भावः इति मन्यते। गुरुमहोदय वदतु। स्वामित्वं स्वामित्वम् अस्ति। स्वामित्वं मम अस्ति। स्वामित्वं मम अस्ति, मम लेखन्याः विषये स्वत्वम् अस्ति। तर्हि अहं स्वामी, मम मनसि एतस्याः लेखन्याः विषये स्वत्वभावः अस्ति। एषा लेखनी मम अस्ति इति मम भावः अस्ति। तर्हि स्वामित्वं स्वत्वम् इति वक्तुं शक्नुमः। तयोः भावः स्वस्वामी भावः। स्पष्टम्? उदाहरणरूपेण प्रायः स्पष्टता जायते। अन्यत् कीदृशः भावः भवितुम् अर्हति, सम्बन्धः भवितुम् अर्हति? जन्यजनकभावः। अस्य उदाहरणं चिन्तयामः तर्हि किं वदामः? भूमितः सस्यानि जायन्ते। स्पष्टम् उदाहरणं? भूमितः सस्यानि जायन्ते खलु। नो चेत् कश्चन घटः अस्ति चिन्तयतु, तत्र काचित् मृत् अस्ति। मृद् इत्युक्ते किं वदामः? what is it? क्ले। क्ले, आमाम् आमाम्, क्ले क्ले। तर्हि मृदः घटः जायते। मृदः इति पंचमी। मृदः घटः जायते। स्पष्टं? तर्हि घटस्य उत्पादनं कस्मात् भवति? मृदः भवति। स्पष्टं? फ्रॉम क्ले पॉट इज बॉर्न। जन्यजनकभावः। आत्मजः आत्मजापि जन्यजनकभावः। सत्यम्, उत्तमं। तथापि सुलभम् उदाहरणं। तर्हि माता अस्ति चेत् मातुः पुत्रः जायते। स्पष्टं? प्रायः सुलभम् उदाहरणं। जन्यजनकभावः। दशरथस्य पुत्रः, कः भावः अत्र? जन्यजनकभावः। अत्रापि पश्यन्तु, अत्रैव दत्तानि सन्ति। तर्हि तृतीयः भावः किम् उक्तमस्ति? अवयव अवयवी भावः। अवयवावयवी भावः इत्युक्ते अवयव अवयवी भावः। अत्र किं भवति? अवयवः इत्युक्ते किं जानन्ति वा सर्वे? पार्ट्, भागः, अवयवः। अवयवी इत्युक्ते यस्य भागः, यस्य अवयवः, सः अवयवी। तर्हि यदि अहं मम शरीरः अवयवी इति चिन्तयामि चेत् मम हस्तः एकः अवयवः, मम शिरः द्वितीयः अवयवः इति चिन्तयितुं शक्नुमः। तर्हि आहत्य अहम् अवयवी, एते सर्वे मम अवयवाः। तर्हि अत्र कीदृशः सम्बन्धः? स्वामित्वम् इति वक्तुं शक्नुमः।
किन्तु मुख्य भावः किमस्ति? अवयव अवयवी भावः। स्पष्टं? यथा पुस्तकमस्ति, पुस्तके बहु पर्णानि सन्ति, तर्हि अत्र कः भावः? पुस्तकस्य पर्णं प्रति स्वामित्वम् अस्ति वा? नास्ति। एतानि सर्वाणि पर्णानि मिलित्वा पुस्तकं भवति, तर्हि अत्र पुस्तकम् अवयवी, पर्णानि तस्य अवयवानि इति वक्तुं शक्नुमः। स्पष्टं? किल महोदय? पत्रं, क्षम्यतां, पत्रं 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 प्रायः पूर्वमासीत् पर्णं पत्रं पूर्णं पर्णं समानं। स्पष्टं? तर्हि अवयव, यथा सङ्गणकमस्ति, सङ्गणकस्य मध्ये बहवः अवयवाः सन्ति खलु, स्क्रीन् अस्ति, कीबोर्ड् अस्ति, एतादृशाः अवयवाः कस्य? सङ्गणकस्य। तर्हि कः भावः अत्र? स्वस्वामिभावः अस्ति वा? नास्ति। जन्यजनकभावः अस्ति वा? नास्ति। तर्हि कीदृशः भावः? अवयव अवयवी भावः। स्पष्टं? जालस्थानं जालपुटम्। उत्तमं। जालस्थानं जालपुटम्, एकस्मिन्नेव जालस्थाने बहूनि जालपुटानि। उत्तमं। तर्हि अत्र उदाहरणानि पश्यन्तु। राज्ञः पुरुषः कीदृशः भावः? स्वस्वामी भावः। स्वस्वामी सत्यं। तर्हि पुरुषः अत्र राजा अस्ति, अनयोः स्वस्वामी भावः अस्ति। दशरथस्य पुत्रः, अत्र कीदृशः भावः? जन्यजनकभावः। तेन एव क्रमेण अत्र दत्तमस्ति। वृक्षस्य पर्णं कीदृशः भावः? अवयव अवयवी भावः। उत्तमम्। अवयव अवयवी भावः। अत्र अवयवः किम्? अवयवी कः? वृक्षः अवयवी, अवयवः पर्णं। पर्णम्। उत्तमम्। अत्र जन्यजनकभावः, जनकः दशरथः, दशरथः, जन्यः पुत्रः जन्य। उत्तमम्। अत्रापि स्वस्वामी भावः। अत्र स्वामित्वं कस्य? राज्ञः। राज्ञः। स्वत्वं पुरुषस्य पुरुषः इत्येव खलु। तर्हि एतादृशाः भावाः कारकप्रकरणे उक्तानि वा न वा? न उक्तानि। शेषः। तर्हि शेषः इति अत्र आगच्छति। शेष इत्यनेन एतादृशाः भावाः ये सन्ति तेषाम् अत्र उल्लेखः। तर्हि एवं च कर्मादिकारकेषु द्वितीयादयः प्रवर्तन्ते, प्रातिपदिकार्थे च प्रथमा भवति। एतत् वयं पठितवन्तः। तर्हि स्वस्वामी भावादि सम्बन्धे अत्र आदि इत्यनेन किं सूचितं? न केवलं स्वस्वामी भावः, किन्तु अन्ये अपि ये भावाः सन्ति, यथा जन्यजनकभावः, अवयव अवयवी भावः इत्यादयः ये भावाः, तेषां विषये, तादृशसम्बन्धविषये स्वस्वामी भावादि सम्बन्धे षष्ठी भवतु इति परिवसन्नः अर्थः। परिवसन्नः इत्युक्ते रिजल्टंट, रिजल्टिंग मीनिंग। That's the conclusion. पर्यवसन्न अर्थः किं? स्वस्वामी भावादि सम्बन्धे षष्ठी स्यात् इति। आरम्भिकस्तरे तु वयं वदामः खलु सम्बन्धः षष्ठी इत्युक्ते, किन्तु सम्बन्धः इत्युक्ते किं? केवलं केवलं एकविधः सम्बन्धः अस्ति वा? न वा। तत्रापि बहवः प्रकाराः सन्ति, यथा अत्र त्रयः प्रकाराः दत्ताः। स्पष्टम्? तस्यैव निरूपणम् अत्र अग्रे जायते। अग्रे जेके महोदय पठतु। राज्ञः पुरुषः, राजसम्बन्धी पुरुषः इति राज्ञः पुरुषः इत्यस्य अर्थः। एतादृशे अर्थे राजा विशेषणम्, अतः सः अप्रधानम्। पुरुषः विशेष्यः, अतः सः प्रधानम्। अत्र अप्रधानात् राज्ञः षष्ठी प्रकृतसूत्रेण राजनिरूपितसेवकत्वसम्बन्धवान् पुरुषः इति शब्दबोधः। शब्दबोधः इति अत्र कश्चित् अत्रापि काचित् प्रक्रिया अस्ति। सम्बन्धः कथं सूचयामः इत्यस्य विषये तस्य इदानीमेव चिन्ता मास्तु। केवलम् अर्थं ज्ञात्वा अग्रे सरेम। अर्थः तु स्पष्ट एव खलु। राजसम्बन्धी पुरुषः इति राज्ञः पुरुषः इत्यस्य अर्थः। अत्र किं भवति? कश्चन विशेष्यः अस्ति, किञ्चित् विशेषणम् अस्ति। तर्हि विशेष्यः कः? विशेषणं किम् अत्र जेके महोदय? राजा विशेषणं, पुरुषः विशेष्यः।
विशेष्यः तर्हि प्रधानत्वम् अप्रधानत्वं कस्य इत्युक्ते यः विशेष्यः सः प्रधानम् इति वयं जानीमः। यथा सुन्दरः बालकः इति वदामः चेत् अस्माकं लक्ष्यं कुत्र अस्ति? बालकं प्रति, बालके अस्ति खलु। तर्हि बालकः विशेष्यः तदेव प्रधानम्। तर्हि सुन्दरः इति विशेषणं, सुन्दरः भवतु, वीरः भवतु, शूरः भवतु, गुणवान् भवतु, एतादृशानि सर्वाणि विशेषणानि तत् अप्रधानानि। प्रधानं किं? बालकः। तथैव विशेष्यः प्रधानम् इत्येव आशयः। तर्हि अत्र पुरुषः विशेष्यः प्रधानं, तस्य का विभक्तिः इति पुरुषः यत्र कुत्रापि वाक्ये आगच्छति तत्र कर्तृत्वं भवितुम् अर्हति विशेषस्य। तर्हि विशेषणस्य किम् इति प्रश्नः उदेति। तर्हि अप्रधानात् राज्ञः षष्ठी प्रकृतसूत्रेण इत्येव विषयः। यथा एतत् स्पष्टं वा? अत्रापि प्रश्नः भवितुम् अर्हति खलु। अत्र सम्बन्धः अस्ति, कीदृशसम्बन्धः? सस्वामी भावसम्बन्धः। तर्हि अत्र स्वामी अस्ति, सत्त्वम् अस्ति, कस्य षष्ठी भवतु इति प्रश्नः। तर्हि यत् अप्रधानम् अस्ति, यत् विशेषणम् अस्ति, तस्य षष्ठी। यथा राज्ञः पुरुषः गच्छति, अत्र किं? गमनक्रिया। गमनक्रियायाः आश्रयः कः? पुरुषः वा राज्ञः? पुरुषः इत्येव मुख्यविषयः। तर्हि पुरुषस्य तु अन्येन केनचित् सूत्रेण प्रथमा विभक्तिः भवति। राज्ञस्य किं? राज्ञः किम् इति प्रश्ने सति राज्ञः शेषे षष्ठी इति सूत्रेण, प्रकृतसूत्रेण षष्ठी भवति इत्येव विषयः। स्पष्टः? हाँ, तर्हि जेके महोदय महोदय, पठतु। अत्र पूर्वस्मिन् पुटे एव राजनिरूपितसेवकत्वसम्बन्धवान् पुरुषः इति, तत्र युवराजा इति तादृशं राज्ञः पुरुषः न वा? विवक्षितं किम् अस्ति? कः अर्थः विवक्षितः इति ज्ञात्वा एव वक्तुं शक्नुमः। कस्मिंश्चिदपि वाक्ये तेन वाक्येन वक्तुः विवक्षा का इति अस्माभिः चिन्तनीया पूर्वं, तदनन्तरमेव कारकं किम् इति वक्तुं शक्नुमः। तर्हि युवराजः अस्ति चेत् तत्रापि यदि केवलं सम्बन्धः एव सूचितः भवति चेत् एतादृश एव प्रयोगः। किन्तु दशरथस्य पुत्रः, अत्र सम्बन्धः भिन्नः खलु, तत्र जन्यजनकभावः। अस्तु, तर्हि अत्र किमस्ति? राजनिरूपितसेवकत्वसम्बन्धवान् पुरुषः। तर्हि अत्र किं भवति? प्रायः वयं किं वदामः? पुरुषः, कस्य पुरुषः? राज्ञपुरुषः। कः भावः, कः सम्बन्धः? तर्हि अत्र सस्वामी भावः सम्बन्धः इत्यपि स्पष्टमस्ति। तर्हि पुरुषः इत्यस्य विशेषणं राजा इति वयं वदामः। तर्हि किमर्थं विशेषणं? कीदृशविशेषणम् इति अत्र राजनिरूपित इत्युक्ते राजपदेन निरूपित सेवकत्वसम्बन्धवान् पुरुषः। अयं पुरुषः विशेषः, अयं पुरुषः सम्बन्धवान्। कीदृशसम्बन्धवान्? सेवकत्वसम्बन्धवान्। एतादृशं सेवकत्वं कथं निरूपितं भवति अत्र? तर्हि राजापदम् अस्ति अत्र, राजनिरूपितसेवकत्वसम्बन्धवान् पुरुषः इति शब्दबोधः। इत्युक्ते अत्र अनयोः शब्दयोः कश्चन बोधः जायते। कः बोधः जायते इत्युक्ते अयं बोधः जायते इति एषा सर्वा प्रक्रिया तर्कसङ्ग्रह नाम्ना किञ्चित् अस्माकं शास्त्रे ग्रन्थः अस्ति, तत्र बहु किञ्चित् उक्तमस्ति। तर्हि अस्य विषये चिन्ता मास्तु, केवलम् अस्य पदस्य अर्थः स्पष्टः वा? राजनिरूपितसेवकत्वसम्बन्धवान् पुरुषः इति एकैकं पदं गृहीत्वा वयं ज्ञातुं शक्नुमः खलु। सम्बन्धवान् निरूपित इति तत्र किञ्चित् भ्रमः अस्ति। निरूपित इत्युक्ते इण्डिकेटेड् इति चिन्तयतु। इण्डिकेटेड्, निरूप्य निरूपकभावः इति। वदतु। Directed, indicated, directed might be better. Basically, okay. Or illustrated. Nirupit, illustrated, directed. Rajapadena nirupitah
सेवकत्व सम्बन्धवान् पुरुषः इति शाब्दबोधः। अस्तु, तर्हि अग्रे सरेम। अन्यः प्रश्नः? शाब्दबोधः अपि तद्धितः शाब्दबोधः आम्, प्रायः आम्। दशरथस्य पुत्रः जे.के. महोदय। दशरथस्य पुत्रः अस्यार्थः दशरथसम्बन्धी पुत्रः इति। एतादृशे अर्थे दशरथः अप्रधानं, पुत्रः प्रधानम्। अप्रधानात् दशरथात् षष्ठी प्रकृतसूत्रेण दशरथ निरूपित अपत्यत्व अपत्यत्व संबंधवान् पुत्रः इति शब्दबोधः। तर्हि अत्र जन्यजनकभावः तस्य एव पर्यायपदम् अपत्यत्व सम्बन्धः। अपत्यम् इति जानीमः, दशरथस्य अपत्यं रामः। अपत्यं पुमान् रामः। पुमान् रामः, सत्यं। तर्हि अपत्यत्व सम्बन्धः इत्युक्ते जन्यजनकभावः एव सूचितः। तर्हि दशरथपदेन निरूपितः अपत्यत्व यः सम्बन्धः तं गृह्णाति कः? पुत्रः, सम्बन्धवान् पुत्रः इति शाब्दबोधः। स्पष्टम्? एतत् अयं परिच्छेदः। तर्हि जे.के. महोदय अन्तिमं परिच्छेदं पठतु। तत्र दशरथः पिता इत्यपि निरूपणम् आवश्यकं किल महोदय? तस्य अर्थज्ञानबोधः जायते आरम्भे खलु। अत्र दशरथः अस्ति, पुत्रः अस्ति, कः जन्यः कः जनकः इति अस्माभिः ज्ञातव्यं भवति। तत् सर्वं ज्ञात्वा एव वक्ता वदति खलु। दशरथस्य पुत्रः एतादृशं वाक्यं वक्तुः वदति चेत् तस्य मनसि स्पष्टता अस्ति एव, अयं पुत्रः, अयं जनकः इति। तदनन्तरमेव सः दशरथस्य इति वदति। तर्हि अत्र रिवर्स् इंजिनियरिंग कृतम् अस्माभिः। तर्हि अत्र दशरथपदं दशरथनिरूपित अपत्यत्व सम्बन्धवान् पुत्रः। Mother, doubt exists. वदतु। It is simple sambandh, isn't it? All three of them. But different types. See, atra. True, but it is still basically sambandh only, right? 60 types of sambandh sambandh. shashti only, isn't Correct. it? Correct. The categories of sambandh are pointed out here. At three of them. There are more of these. But you are right. Sambandha shashti. In all these three cases, it is sambandha shashti. But when we say sambandha, what type of sambandha? Okay. Green, light green, dark green. See, in our shastram, this topic is extremely seriously taken. The whole epistemology it boils down to this. See, in any sentence, what is a sentence? It's a set of related words. Padanam samuha. But asambandha padanam samuha asti va vakyam. Arthavat sambandha padanam samuha. Satyam. So only set of related words is sentence, and sentence is our basic construct of knowledge. Right? Although we put a lot of emphasis on word is not enough. One word. Right? In sentences, we have words, multiples. Are they random? No. They're related. The immediate question is related by what? And what are the types of relation? That is, and then there are more categories like nitya sambandha, anitya sambandha, etadrasham bahu mahan vichara asti. This topic probably only in our scriptures and our books, this topic is studied, analyzed at great depths. Once you start studying it, you will understand why it is done and why it is important. I'll tell you very short. In very short, see, everything that our ancestors studied had the same purpose, which is liberation. Okay, liberation of beings from sorrow. This is slight digression. Let me quickly wrap it up. So one might say, how does study of vakyas and meanings is going to lead to liberation? Okay, so the fundamental principle here is that
there are mainly three entities in any experience. There is an experience, the field of experience. Okay. There is an instrument of experiencing, and there is an experiencer. Outside of three, there is no existence. Okay, so this could be a little abstract, so bear with me for a moment and we'll keep it short. So when we say sorrow or joy, what is it? It's an experience. The next question, what is an experience? Experience has these three things. What is experienced, the instrument by which it is experienced, and the experiencer who is experiencing. Okay. Now, our ancestors have studied all these three aspects in the most possible detail. And they said, if you understand any one of these three in depth, you will understand sorrow and you'll get out of it. Okay. So if you take each one of this, experiencer, who is the experiencer? Now, Vedanta goes in depth into that, who am I, and, what is my true nature, Brahma. That science goes into the details of who is the experiencer. So there, Vedanta Shastra, Mimamsa Shastra, these are the primary ones. Okay. Now the next comes, okay, what is the instrument of experiencing? Right. Now over there, it's all about mind and body at that time, or the other instruments. So Yoga Shastra, that goes into the details of that part. Okay. Through Yoga Shastra, then you understand mind, the instrument. And if you really understood that well, you'll be liberated. That's their claim. The third one, which is more interesting, kind of not so intuitive, is what is experienced. Over there, Nyaya Shastra, Vaisheshika Shastra, they say if we just understand everything around you really properly, then you will naturally understand its limitations and you'll get out of it. Over there, then the question becomes, okay, experienced. How do you understand experienced? What does understanding mean? What does knowledge mean? What are the things that exist? Kim nama padartha? How many types of padarthas are there? What is their relationship? Is mind a padartha? Is atma a padartha? Okay, so that's all been totally analyzed. And by understanding that, you'll get liberated. So if you think of these things in that context, everything that we studied, analyzed, systematically put together is immensely valuable. And I'll stop that soapbox. Is that Awesome. a kind of Jnana Yoga kind of experience? Jnana Yoga? That is the Jnana. So everything is Jnana here, right? Jnana of what is the question? Jnana of self is Vedanta Mimamsa Shastra. Okay. Jnana of experienced is the Nyaya Vaisheshika Shastra. Oh, okay. And Jnana of the instrument is the yoga and what's the other? Yoga Shastra, and I'm missing that pairs with Yoga Shastra. There are 6 schools of philosophy in Hinduism. Right. Okay. So the one that goes with yoga, the name is slipping my mind at the moment. So these 6 schools of philosophy could categorize into these three. 2 deal with experienced, 2 deal with the instrument, 2 deal with the self. And they all have the same purpose, liberation. And they all are Sankhya. through the knowledge. Sankhya. Sankhya There you and go. It's Sankhya and yoga. Thank you. Sankhya and yoga, they're about the instrument. Nyaya and Vaisheshika are about the experienced. And Vedanta and Mimamsa are about self. See. Okay. Now, all of them use a certain structure collectively. There's a certain terminology that is used, certain framework of how to define something that is used. And that is all later shared by using a common framework there, which is codified in something called as Tarka Sangraha. Okay, that's where you will see all of this kind of usage. Dasharatha Nirupita Apatyatva Sambandhavan Putraha. Right. So this analysis is necessary because you have to very clearly formulate what is what. So that comes from there. So they use this in Vakaranam also later, this kind of language. Okay.
as a sidebar. UB Mahoday, hope that maybe raises more Awesome. questions. That's awesome. It Yeah. is- Philosophy is strength of our scriptures. It's just Amazing. awesome. Amazing. Amazing. Yep. I mean, yeah. The depth and the breadth we have is like it's a different league. The rest of the philosophies are in a different league altogether. Yep. And it's Astu. very different from Hawaii. Very different from Hawaii language. that's good. That's apt analogy, maybe. Indeed. Astu. तर्हि वृक्षस्य पर्णं जेके महोदय समापयतु. वृक्षस्य पर्णम् अस्यार्थः वृक्षसम्बन्धी पर्णम् इति एतादृशेऽर्थे वृक्षः अप्रधानं पर्णं प्रधानम् अप्रधानात् वृक्षात् षष्ठी प्रकृतसूत्रेण वृक्षनिरूपित अवयवत्व सम्बन्धवत् पर्णम् इति शब्दबोधः. तर्हि अयं सम्बन्धः कीदृशः अवयवत्वसम्बन्धः पूर्वस्मिन् वाक्ये अपत्यत्वसम्बन्धः इति अत्र उक्तमस्ति. तर्हि सामान्यं किं सम्बन्धः तर्हि सम्बन्ध षष्ठी इति वयं जानीमः. तर्हि अन्यः एकः यत्र अप्रधान सम्बन्धः अस्ति तत्र षष्ठी प्रायः तस्य एव अपादानम् अपि भवितुम् अर्हति किल महोदय. न तत्रैव अप्रधानं सम्प्रदानम् इति अपादानं अप्रधानं प्रधानम् इति अत्र षष्ठी विषये अस्ति. सम्प्रदानम् अपादानम् इति पञ्चमी विषये अपि अस्ति किल. तत्र अपादानमेव अप्रधानमपि अन्यस्मिन् समये प्राप्तुं शक्नोति किल. अत्र प्रधानम् इति खलु. प्रधानम् अप्रधानम् इत्युक्ते मुख्यं गौणम् इत्येव विषयः. अपादाने किन्तु मुख्यविषये एव अपादानम् अपि भवितुं शक्नोति किल. न महोदय अत्र कोऽपि क्रिया नास्ति. क्रिया सम्बन्ध एव नास्ति अत्र. सत्यम्. अत्र नास्ति किन्तु यदा वयं किमपि सम्बन्धं कल्पयामः तत्र मुख्यविषये एव अप्रधानं भवति किल. प्रायः भवति अत्र अपादानं भवति किल. एतादृशविषये प्रायः द्विकर्मकधातूनां विषये कर्मणि किं भवति तत्रापि प्राधान्यं कस्य इत्यस्य विषये वयं चिन्तितवः. प्रायः भवति तं विषयं स्मरति इति अहं मन्ये. तर्हि अस्तु तस्य अस्य च भ्रमः भवितुम् अर्हति. So don't mix up those two concepts. Okay, so I think we had kind of looked at the pradhanyam gaunam when we studied the dvikarmaka dhatu, but don't get confused over there with this one. Ayam vishaya spashtava etat spashtamasti chet let's stay on this track. अस्तु यत्र अन्यः एकः विषयः अस्ति. शैलजा महोदय पठतु. देवदत्तः मातुः स्मरति. देवदत्तः मातुः पेमराज न भवती एव पठतु. अस्तु. देवदत्तः मातुः स्मरति. अस्मिन् वाक्ये देवदत्तः कर्ता. माता कर्म भवितुं योग्या. यत्र कर्मत्वेन मातृकर्मकं स्मरणम् अविवक्षित्वा सम्बन्धसामान्यं मातृसम्बन्धि स्मरणां विवक्ष्यते तत्र षष्ठी स्यात्. अतः अत्र मातृशब्दात् षष्ठी. देवदत्त कर्तृकं मातृसम्बन्धि स्मरणम् इत्यर्थः उपर्युक्तस्य वाक्यस्य. यदि कर्मत्वेन मातृकर्मकं स्मरणं विवक्षा तदा द्वितीया भवेतेव. देवदत्तः मातरं स्मरति इति. एवं भजे शम्भोश्चरणयोः इति. यदि हिंदी भाषायां यदि सर्वे जानन्ति वा न वा हिंदी भाषाम् इति न जानामि किन्तु उसने माँ को याद किया. जानती वा अर्थ सर्वे? ओके. और somebody says उसने माँ का याद किया, माँ की याद की. उसने माँ की याद की, उसने माँ को याद किया. वाक्यद्वयं खलु. When I say माँ की याद की, he is remembering about mother.
when I say माँ को याद किया, it means he is remembering mother. Mother. हाँ, he is remembering about mother, he is remembering mother. वाक्यद्वयं भेदः अस्ति वा न वा? भेदः अस्ति खलु? Vedasti. हाँ, अस्मिन् वाक्ये देवदत्तः मातुः स्मरति, अत्र मातुः षष्ठी खलु? तर्हि देवदत्तः साक्षात् मातरं स्मरति अथवा मातुः विषये स्मरति? अत्र मात्र कर्मकं नास्ति, मात्र संबंधी स्मरणम् अस्ति। मम माता एतादृशी, तया एतादृशं कृतम् अस्ति पूर्वं, किमपि वचनम् एतादृशं किमपि भवतु। तर्हि अस्मिन् वाक्ये कर्ता तु देवदत्तः इति स्पष्टं, माता कर्म भवितुं योग्या, एतत् तु स्पष्टं, कर्म भवितुम् अर्हति अत्र माता, किन्तु यत्र कर्मत्वेन मात्र कर्मकं स्मरणम् अविवक्षित्वा तस्य स्थाने संबंध सामान्यं मात्र संबंधी स्मरणं विवक्षते, तत्र षष्ठी स्यात्, अयं नियमः। स्पष्टम्? अतः अत्र मात्र शब्दात् षष्ठी, देवदत्त कर्तृकम् इति तु स्पष्टं, कर्ता तु देवदत्तः, देवदत्त कर्तृकं मात्र संबंधी स्मरणम् इति अर्थः उपर्युक्तस्य वाक्यस्य, उपरि उपर्युक्तस्य वाक्यस्य। कः अर्थः? देवदत्तस्य मातुः स्मरणम्। यदि कर्मत्वेन साक्षात् मातरं मात्र कर्मकं स्मरणं विवक्षा भवति चेत् तदा किं? द्वितीया भवेत्। उदाहरणार्थं देवदत्तः मातरं स्मरति इति, अत्र न कोऽपि दोषः। यदि एतादृशं वाक्यम् अस्ति देवदत्तः मातरं स्मरति, तत्र दोषः नास्ति, किन्तु देवदत्तः मातरं स्मरति, देवदत्तः मातुः स्मरति, अनयोः वाक्योः भेदः जायते। कः भेदः इत्युक्ते अत्र साक्षात् मातुः स्मरणं, मातरं स्मरति, अत्र मातुः सम्बन्धकं स्मरणं भवति, मात्र सम्बन्धं स्मरणं, मात्र सम्बन्धी स्मरणं भवति। अयमेव विषयः। स्पष्टं? यत्र षष्टिः अस्ति तत्र कर्तुः प्राधान्यम् अस्ति, यत्र द्वितीया अस्ति तत्र कर्म प्राधान्यम् अस्ति वा महोदय? न, तथा न। अत्र देवदत्तः मातरं स्मरति इति अस्ति चेत् तत्र कर्मस्य प्राधान्यम् अस्ति किल? तत्र देवदत्तः मातरं स्मरति, अत्र प्राधान्यम् इति न। देवदत्तः मातरं स्मरति, अत्र देवदत्तः साक्षात् व्यक्तिरूपेण मातरं स्मरति, साक्षात् या माता तां व्यक्तिरूपेण देवदत्तः स्मरति। किन्तु अत्र देवदत्तः मातुः स्मरति इत्युक्ते न केवलं माता व्यक्तिरूपेण, किन्तु मात्रा या कापि कृतमस्ति पूर्वं, तया कस्मिंश्चित् प्रसंगे किंचित् उक्तमस्ति, एतत् सर्वम् इत्युक्ते सर्वमिति न, मात्र संबंधी तस्य स्मरणं भवति इति भेदः, अर्थभेदः। प्राधान्यमिति न, साक्षात् अर्थभेदः अस्ति अत्र। स्पष्टम्? द्वयोः वाक्योः कर्ता तु देवदत्तः सः एव, क्रियास्मरणक्रिया एव, तत्रापि न कोऽपि भेदः। केवलं मातरं स्मरति इत्यत्र मातुः व्यक्तिरूपेण स्मरणम्, अत्र मातुः सम्बन्धरूपेण स्मरणम्, अयं भेदः। स्पष्टम्? तर्हि अग्रे कृष्णस्य गमनं, तर्हि विद्या महोदय अस्ति वा? महोदय क्षम्यताम्, अहं कार्याने अस्मि, अहं शृणोमि महोदय। अस्तु, चिन्ता मास्तु। तर्हि शैलजा पेम्मारोजु महोदय। अस्तु महोदय। कृष्णस्य गमनं श्लोकस्य पाठकः कर्मणोः कृद्योगे कर्तरि कर्मणि च षष्ठी स्यात्। प्रायः भाव कृत् प्रत्ययान्तानां त्वातु मुनौ विहाय योगे
कर्तुः कर्मणि च षष्ठी स्यात् नुल् तृजन्तानां योगे कर्मणि षष्ठी स्यादिति स्मरणं सुकरम् केषाञ्चन कृदन्तानां योगे न लोकाव्यय इति निषेधात् केषाञ्चित् तु स्यायि पिब दद इत्यादीनां कर्ता वा कर्मणा वा सह प्रयोगस्वैव वैरल्यात् प्रायः इत्युक्तम्। तर्हि एकवारं सुलभतया अत्र एकैकं वाक्यं द्रक्ष्यामः। कृष्णस्य गमनम् इत्यस्य कः अर्थः? कृष्णः गच्छति। गच्छति, तर्हि अत्र गमनक्रिया तु अस्ति एव। तर्हि गमनम् गमनक्रिया। इत्यस्य कः अर्थः? गच्छति गमनम्, अनयोः पदयोः भेदः अस्ति खलु? तिङन्तः ल्युडन्तः। तत्र व्याकरणदृष्ट्या, किन्तु साक्षात् अर्थभेदः कः इति चिन्तयामः एकनिमिषम्। गमनम् इत्यनेन किं सूचितम्? प्रोसेस्, Act of going. Act of going. सत्यम्, उत्तमम् उत्तमम्। तर्हि act of going इति एतत् वर्ब् अस्ति वा नौन् अस्ति? act of going खलु? नौन् अस्ति। उत्तमम् उत्तमम् उत्तमम्। एतत् कृदन्तपदम् अस्ति, अत्र act of going इति चिन्तयितुं शक्नुमः। उत्तमम्। तर्हि अत्र क्रिया तु अस्ति एव, किन्तु एतत् तिङन्तपदं नास्ति, साक्षात् क्रियापदं नास्ति, कृदन्तपदम् अस्ति। अयं कृदन्तपदम्, एतत् कृदन्तपदं, तत्र कश्चन प्रत्ययः, गम् धातुः अन् प्रत्ययः अस्ति, नपुंसकलिङ्गरूपेण गमनम् इति भवति इति वयं जानीमः। गमनं, पठनं, चलनम् एतादृशं वयं बहूनि पदानि जानीमः। तर्हि अत्र साक्षात् क्रियापदं तु नास्ति, कृदन्तपदम् अस्ति, किन्तु अत्रापि क्रिया तु अस्ति एव। तर्हि अस्याः क्रियायाः आश्रयः कः इति वयं प्रष्टुं शक्नुमः। यत्र कुत्रापि क्रिया भवति तस्य यः आश्रयः सः कर्ता, न केवलं तिङन्तपदेन, किन्तु अन्यैः अपि पदैः यदि क्रिया सूचिता भवति चेत् तत्र वयं सः एव प्रश्नः प्रष्टुं शक्नुमः, तमेव प्रश्नं प्रष्टुं शक्नुमः। अस्याः क्रियायाः कर्ता कः, तस्याः क्रियायाः आश्रयः सः कर्ता, अयं सः एव नियमः अत्रापि। तर्हि अत्र गमनक्रिया, अत्र गमनक्रियायाः आश्रयः कः? अत्र कृष्ण खलु? तर्हि कृष्णस्य तृतीया विभक्ति भवितुमर्हति, कर्तृकरणयोः तृतीया इति अस्माभिः पठितं। नो चेत् यदि साक्षात् अभिहित भवति चेत् प्रातिपदिक यत् सूत्रमस्ति तेन सूत्रेण प्रथमा भवितुमर्हति, किन्तु अत्र न प्रथमा दृश्यते न तृतीया विभक्ति दृश्यते, अत्र षष्ठी विभक्ति दृश्यते। कृष्णस्य गमनम्, स्पष्टं? तथैव अत्र पश्यतु, श्लोकस्य पाठकः, पाठकः अत्रापि पठधातुः अक् प्रत्ययः। पाठकः वयं जानीमः, पाठक इत्यस्य कः अर्थः? अध्यापक, पाठकः, चालकः, एतादृशानि पदानि। तर्हि अत्र पठनक्रिया, पठनक्रिया अत्र श्लोकस्य पठनक्रियायाः कः सम्बन्धः? यथा अत्र गमनक्रियायाः कर्ता कृष्णः, अत्र पठनक्रियायाः श्लोकः किं? कर्ता कर्म खलु? कस्य पठनं जातम् अत्र? श्लोकस्य। तर्हि पठनक्रियायाः कर्म श्लोकः इति वक्तुं शक्नुमः। तर्हि यद्यपि स्थूलतया एते द्वे वाक्ये समानरूपे दृश्यते अस्माभिः, तत्र भेदः अस्ति, मुख्यभेदः अस्ति। अत्र गमनक्रिया, अत्र पठनक्रिया, अत्र गमनक्रियायाः कर्ता कृष्णः, अत्र पठनक्रियायाः कर्म श्लोकः इति भेदः। पठनक्रिया वा पाठनं वा महोदय? पाठनमपि अस्ति, किन्तु क्रियापठनक्रिया खलु? पाठनक्रिया भिन्नं, पठनक्रिया भिन्नं।
पाठकः इत्युक्ते यः यः पठति पठति वा पाठयति वा? यः पठति पठति। स एव। चालकः तत्र प्रायः भेदः श्लोकस्य चालयति। क्षम्यताम् अत्र पाठकः इति यः पाठयति सत्यं सत्यम् अस्तु तत्रापि कर्म एव श्लोकपदस्य तु अत्र प्रयोजनं कर्मरूपेण एव भवति किन्तु यथा भवती उक्तवती तदेव स्पष्टं पाठकः इति सः पाठयति स्पष्टं तर्हि पाठनक्रियायाः कर्म श्लोकः उत्तमं मया एव दोषः जातः तत्र क्षम्यताम् तर्हि कर्म श्लोकः इति तु सत्यं स्पष्टं तर्हि अत्र किम् उक्तमस्ति कर्तृकर्मणोः कृति षष्ठी भवतु इति सूत्रस्य विधानं कृति इत्युक्ते किं कृत्प्रत्यये कृत्प्रत्ययाः सन्ति बहूनि सन्ति कृत्प्रत्ययाः बहवः सन्ति सप्तमी अत्र कृति इत्युक्ते कृत्प्रत्यये कर्तृकर्मणोः षष्ठी इत्यस्य किं वदामः तत्र पूर्वस्मिन् सूत्रे अस्ति खलु षष्ठी इत्यस्य तर्हि कर्तृकर्मणोः कृति इत्यनेन कस्य षष्ठी इति उक्तमस्ति अत्र उदाहरणार्थम् अत्र कृष्णगमनम् अत्र कृष्ण किं कर्ता तस्य षष्ठी अत्र श्लोकस्य पाठकः श्लोकः किं कर्म तस्य षष्ठी इत्येव अत्र उक्तमस्ति तर्हि अत्र किञ्चित् अन्यत् विश्लेषणमस्ति निरूपणमस्ति प्रायः भावकृत् प्रत्ययान्तानां योगे कर्तुः कर्मणि च षष्ठी स्यात् तर्हि कृत् प्रत्ययानामपि प्रकाराः सन्ति तत्रापि भावप्रत्ययः किञ्चित् अस्ति कृत् प्रत्ययानां विषये अग्रे पठेम यदि भवन्तः सर्वे इच्छन्ति तर्हि किन्तु अत्रैव बहु गभीरा चर्चा मा भवतु तस्य केवलं कृत् प्रत्ययाः तिङ् प्रत्ययः इति वयं जानीमः कृत् प्रत्ययानां बहूनि उदाहरणानि सन्ति शत्रु शान चित्वा तुमुन् तवतु एते सर्वे कृत् प्रत्ययाः तर्हि तस्य एकः प्रकारः भावकृत् प्रत्ययः तर्हि भावकृत् प्रत्ययान्तानां योगे कर्तुः कर्मणि च षष्ठी स्यात् अत्र द्वे उदाहरणे दत्ते तर्हि तस्य एक सामान्यरीत्या कथं वदामः चेत् नुल् अक् प्रत्ययः यथा अत्र पाठकः अत्र तृजन्तानां योगे कर्मणि षष्ठी स्यात् स्मरणं सुकरम् इति उक्तमस्ति अत्र तर्हि अस्य विवरणमस्ति अग्रेव केषाञ्चन कृदन्तानां योगे निषेधः अपि भवति कुत्र निषेधः भवति तदपि अग्रे आगच्छति द्रक्ष्यामः तर्हि उदाहरणं दृष्ट्वा अग्रे सरेम प्रथमम् उदाहरणं शैलजा महोदय एव अग्रे पठतु अत्र कृष्णस्य गमनम् कृष्णस्य गमनम् इत्यत्र गमनाश्रयत्वात् कृष्णः कर्ता गमनम् इति कृदन्तः ल्युट् अन् अतः तद्योगे कर्तरि षष्ठी अन्यथा तृतीया इति तृतीया प्रवर्तेत कृष्णेन गमनम् इति तर्हि यदि एतत् सूत्रं नास्ति चेत् किं कर्तृकरणयोः तृतीया इति अस्माभिः पठितमस्ति सूत्रं तेन सूत्रेण अत्र तृतीया भवितुम् अर्हति कृष्णेन गमनम् इति किन्तु अत्र प्रकृतसूत्रेण कृष्णस्य गमनम् इत्यत्र गमनाश्रयत्वात् कृष्णः कर्ता यद्यपि कृष्णः कर्ता कर्तृकरणयोः तृतीया इत्यनेन तृतीया भवितुम् अर्हति किन्तु तस्य स्थाने अत्र गमनम् इति कृदन्तः ल्युट् इति कृत् प्रत्ययः तत्र ल्युट् इत्यस्य स्थाने अन् इति साक्षात् प्रयुज्यते अतः तद्योगे कर्तरि षष्ठी भवतु इति एतत् सूत्रं वदति तथैव कृष्णस्य गमनम् इति उक्तम् अत्र स्पष्टं तर्हि अग्रे पठतु महोदय श्लोकस्य पाठकः इत्यत्र पठनक्रियायाः कर्मश्लोकः पाठकः इति कृदन्तः नुल् अक् अतः तद्योगे कर्मणि षष्ठी अन्यथा कर्मणि द्वितीया इति द्वितीया प्रवर्तेत श्लोकं पाठकः इति एवम् ओदनस्य पाकः धनस्य अपहर्ता इत्यादयः ज्ञेयाः
तर्हि अन्यानि उदाहरणानि अपि दत्तानि, किन्तु अस्माकं यत् मुख्य उदाहरणमस्ति तत् किमस्ति, अत्र पठनक्रियायाः अत्र पठनपाठनयोः भेदः न उक्तः अत्र, किन्तु क्रिया तु पठनक्रिया एव। पठनक्रियायाः कर्म श्लोकः, पाठक इति कृदन्तः, नूल् प्रत्ययः तत्र अक् इत्येव प्रयुज्यते। तर्हि तद्योगे कर्मणि षष्ठी श्लोकस्य पाठकः। अन्यथा कर्मणि द्वितीया इत्यनेन किं भवितुम् अर्हति, श्लोकं पाठकः, किन्तु तादृशप्रयोगः नास्ति। किमर्थं, तर्हि तस्य विषये महर्षि पाणिनिना एतत् सूत्रं प्रयुक्तम् अस्ति। स्पष्टम्? So, Mahoday, this overrides the other sutram. सत्यं। कर्तृकर्मणयोः तृतीया इत्यस्य स्थाने कर्तृकर्मणोः कृति इति सूत्रं कार्यं करोति अत्र अपवादः। तर्हि इति एतत् अपवादसूत्रम् इति वक्तुं शक्नुमः वा? अस्तु, सत्यं सत्यं, तस्य अपवादः। Because of Krudant. This comes later also. 65 comes later. कर्तृकर्मणयोः तृतीया पूर्वमेव आगच्छति अष्टाध्याय्याम्। No, this 2.365. This overrides कर्तृकर्णयोः तृतीया. कर्तृकर्णयोः तृतीया पूर्वम् आगच्छति. It comes somewhere between these two. 232 to 2346. In between it comes. Okay. We can look at the exact number. But this overrides it. Yes. Spashtam? Spashtam. Kartrakaraniyoho tritya, if you wanted to get the exact number. Someone has it handy before me. 2318. 2318. अस्तु। हाँ, तर्हि एतत् स्पष्टं चेत् अग्रे सरेम। स्मिता महोदय। महोदय। हाँ, साधु खलु इत्यत्र। हाँ। साधु खलु पयसः पानं बालकेन उभयप्राप्तौ कर्मणि उभयोः प्राप्तिः यस्मिन् कृति तत्र कर्मणि एव षष्ठी स्यात्। एकस्मिन् वाक्ये कृद्योगे उभयोः कर्तृकर्मणोः षष्ठी प्रसक्तौ कर्मणि एव षष्ठी स्यात्, न तु कर्तरि इति नियमार्थम् इदं सूत्रम्। पयसः पानं बालकेन इत्यत्र पानक्रियाश्रयः बालकः कर्ता, पयः कर्म, पानमिति कृदन्तं ल्युट् पदम्। अत्र कर्तृकर्मणोः कृति इति कर्तुः कर्मणश्च षष्ठी प्राप्ता अनेन नियम्यते। कर्मणः पयसः एव षष्ठी, न तु कर्तुः बालकात् इति। अतः पयसः पानं बालकेन इत्यत्र कर्मणः पयसः षष्ठी, न तु कर्तुः बालकेन। तर्हि अत्र कश्चन विशेषः विषयः अस्ति। अत्र पयसः पानं बालकेन इत्यस्य कः अर्थः? साधु खलु इत्यस्य चिन्ता मास्तु, किमर्थम् अत्र उक्तमस्ति द्रष्टव्यं। किन्तु उदाहरणम् अत्र अस्ति पयसः पानं बालकेन। कः अर्थः इत्यस्य पर्यायी पदं प्रयुज्य वदतु कृपया स्मिता महोदय। अर्थः वदतु सामान्य पदं प्रयुज्य। बालकः किमपि पिबति। हाँ, किं पिबति? पयसः इत्युक्ते किं? पयस् दुग्धं। पायसम् अस्ति खलु? अस्तु। दुग्धं, क्षीरः, क्षीरं, दुग्धं, दुग्धं क्षीरं पयसः। तर्हि अत्र पयसः इति षष्ठ्यन्तं पदं। पानम् इत्युक्ते पा धातुः, यथा गमनं तथैव पानं। गा धातुः गानं। सत्यं। तर्हि अत्र कृदन्तपदं पानम् इत्युक्ते क्रिया अत्रापि। तर्हि क्रिया का भवति अत्र? पानक्रिया। पानक्रिया। तर्हि अत्र पानक्रियायाः कर्ता कः? बालकः। बालकः। पानक्रियायाः कर्म किं? पयः। पयः इति कर्म। तत्र पयस् इति अस्ति, किन्तु सकारस्य स्थाने विसर्गः आगच्छति, पयः इत्येव। तर्हि पानक्रियायाः कर्म पयः, पानक्रियायाः कर्ता बालकः।
इदानीमेव अस्माभिः किं पठितमस्ति कृत् प्रत्यय यत्र भवति तत्र कर्तृकर्मणोः कृति किं भवति षष्ठी भवति कृत् प्रत्ययः अस्ति कुत्रचित् तत्र यः कर्ता तस्य षष्ठी भवतु यत् कर्म तस्यापि षष्ठी भवतु इति उक्तमस्ति तर्हि अत्र पानक्रिया कृदन्तम् अस्ति अस्याः क्रियायाः कर्ता बालकः अस्याः क्रियायाः कर्म पयः तर्हि द्वयोः अपि षष्ठी विभक्तिः भवितुम् अर्हति वा न वा इति प्रश्नः तर्हि अत्र सूत्रं किं वदति उभयप्राप्तौ इत्युक्ते कर्ता अपि कर्म अपि यदि अस्ति एकस्यैव कृदन्तपदस्य प्रयोगे तर्हि तत्र न द्वयोः षष्ठी किन्तु केवलं कर्मणः षष्ठी इति एतत् सूत्रं वदति उभयोः प्राप्ति यस्मिन् कृति तत्र कर्मणि एव षष्ठी स्यात् अत्र कर्म पयः तर्हि पयसः अस्य एव षष्ठी बालकः बालकस्य मा भवतु अत्र बालकेन एव किमर्थं कर्तृकरणयोः तृतीया इति अस्माभिः पठितं खलु अत्र कर्ता बालकः तस्य तृतीया स्पष्टं तदेव उक्तमस्ति एकस्मिन् वाक्ये कृद्योगे उभयोः कर्तृकर्मणोः षष्ठी प्रसक्तौ कर्मणि एव षष्ठी स्यात् न तु कर्तरि इति नियमार्थम् इदं सूत्रम् पयसः पानं बालकेन इत्यत्र पानक्रियाश्रयः बालकः कर्ता पयः कर्म इति वयं जानीमः पानम् इति कृदन्तं पदं लुट् प्रत्यान्तम् अत्र कर्तृकर्मणोः कृति इति कर्तुः कर्मणश्च षष्ठी प्राप्ता अनेन नियम्यते कर्मणः पयसः एव षष्ठी न तु कर्तुः बालकात् इति अतः पयसः पानं बालकेन इत्यत्र कर्मणः पयसः षष्ठी न तु कर्तुः बालकेन इत्येव तिष्ठति स्पष्टम् So this is a corner case where with the same kradanta padam there is a karta and karma तर्हि द्वयोः षष्ठी मा भवतु इत्येव स्पष्टं वा आम् महोदय अत्र कृदन्तकारणेन कारकषष्ठी भवति all these examples आम् अत्र किमस्ति अत्र अस्माकं विषयः किमस्ति इत्युक्ते षष्ठी विभक्तिः अत्र this is the old आमां तर्हि this कृष्णस्य गमनं should be in कारकषष्ठी I think the old book does not have that. I think you are right. Correct. So after 3 onwards is Karakashashti. Correct. Yeah. Okay. The 1, 2 is definitely it's Sambandha Shashti. Sambandha Shashti, Shesh Shashti. Correct. तत्र कृत् प्रत्ययः नास्ति एव नास्ति अत्र क्रियायाः विषये एव नास्ति खलु केवल सम्बन्धविषयायाम् अत्र सम्बन्धस्य 3 प्रकाराः अत्र केवलं मातुः साक्षात् स्मरणं व्यक्तिस्मरणम् अथवा मात्र सम्बन्धिस्मरणं किन्तु सम्बन्धस्य एव विषयः शेषे षष्ठी इत्यनेन अत्र षष्ठी किन्तु अत्र कृत् प्रत्ययः क्रियां सूचयति तर्हि अत्र कृष्णस्य श्लोकस्य इत्यत्र कारकषष्ठी न तु शेषे षष्ठी so the new book that we have or the book that we have with us I don't know if you can see the book over there it says karakashashti from 3 onwards. So this is an example of Karakashashti. Although initially we said there is no Karakashashti, tatha nasti. Krishnasya gamanam ityatra Krishnasya ityatra sambandha shashti nasti. Gamana kriya Krishna it anayoh sambandha iti nasti. Sakshat gamana kriyayaha karta Krishna. न अपि स्वस्वामी च अत्र उक्तमपि अस्ति किल महोदय अनुक्तमेव शेषः अत्र उक्तम् अस्ति कर्तृकर्मणोः कृति इति उक्तम् अस्ति सूत्रमस्ति आम् तस्मात् कारणात् एतादृश प्रयोगः पूर्वं दृश्यते खलु तदनन्तरमेव महर्षि पाणिनिना सूत्रं प्रयुक्तम् न अशेषे षष्ठी इति तत्र अनुक्तस्य एव शेषे भवति किल अत्र उक्तम् अस्ति अत्र उक्तम् इति नास्ति कृत् प्रत्ययान्तपदमस्ति कर्तृकर्मणोः कृति इति उक्तं किल अनन्तरम् उक्तं 65 अस्ति 2365 comes after sheshe shashti 2350 ukte is before this good question see 2350 whatever is uktam before this after that sheshe shashti so this is general then he comes and says okay for krat pratyaya by the way kartru karmanoh kriti spashtam अस्तु okay
etat spashtam chet, there is some more over here. Maybe we'll just look at this and then we can conclude. UB Mahoday patatu. So this is clear, right? Kartru ubhaya prapto karmani. आम् Tari atra pashyantu. Because this is important. The four understanding of four is important for 5. Idanim patatu UB Mahoday. आम् पञ्चम बिन्दु Hmm. गद्यस्य पीपष्टिषा सर्वस्य Pipatisha. पीपटिषा Pipatisha. पीपटिषा That's it. सर्वस्य Hmm. बालकस्य खादिका आम्रस्य स्त्री प्रत्ययोः अकार्योः नायं नियमः वा स्त्रियां तिन् इति अधिकारविहितयोः अकार प्रत्ययोः कृतोः योगे उभयप्राप्तौ कर्मणि इति बोधितः कर्मण्येव षष्ठी भवति इति नियमो नास्ति इति अर्थः। एवं च कर्तरि कर्मणि च षष्ठी भवति इति फलितम्। तत्र एकवारं वदामि उदाहरणम् अनन्तरं द्रक्ष्यामः। गद्यस्य पिपठिषा सर्वस्य इति वाक्यम्। अत्र पिपठिषा इत्युक्ते किं? पठनस्य यः पठितुम् इच्छति। न इच्छा एव पिपठिषा। यः इच्छति सः इति न। पिपठिषा इति पठनस्य इच्छा। सन् प्रत्ययः। पिपठिषा इत्युक्ते पठनस्य तीव्रा इच्छा इति वक्तुं शक्नुमः। यथा जिज्ञासा, ज्ञाधातुः जिज्ञासा, ज्ञातुम् इच्छा जिज्ञासा। पातुम् इच्छा पिपासा, जानाति वा? पिपासा इत्युक्ते तीव्रा इच्छा पातुं पिपासा। ज्ञातुम् इच्छा जिज्ञासा। बुभुक्षा, भोक्तुम् इच्छा बुभुक्षा। पठितुम् इच्छा पिपठिषा। पिपठिषा अवगतम्? तर्हि पिपठिषा पठनस्य इच्छा। कस्य? सर्वस्य। कस्य विषये? गद्यस्य विषये। गद्यं पद्यम् इति प्रकाराः सन्ति खलु, प्रोज एंड पोएट्री टाइप्स। तर्हि अत्र अस्य वाक्यस्य कः अर्थः? सर्वस्य जनस्य गद्यस्य विषये पठनस्य इच्छा अस्ति। स्पष्टम् इति अर्थः वाक्यस्य। तर्हि पिपठिष्या इति सन् प्रत्ययान्तः कृदन्तपदं पठनक्रिया सूचयति। तत्र कर्ता कः? सर्वः। कर्म किं? गद्यं। स्पष्टम्? एतावत्पर्यन्तं स्पष्टं वा न वा? पिपठिष्या इति सनन्त एकनिमिषम् अहं तत्र पूरीकरोमि वाक्यं। पिपठिष्या इति पठनक्रिया सूचयति, कृदन्तपदम्। अत्र या क्रिया अस्ति तस्याः क्रियायाः कर्ता सर्वः, तस्याः क्रियायाः कर्म गद्यम्। तर्हि पूर्वं यत् सूत्रं पठितम् अस्माभिः, उभयप्राप्तो कर्मणि भवतु। तर्हि अत्र केवलं गद्यस्य इति समीचीनं, सर्वस्य स्थाने सर्वेण भवतु इति वक्तुं शक्नुमः। स्पष्टम्? Why is this introduced? Because if you apply this rule, it should be gadyasya pipatisha sarvena payasah panam balakena. Karma kim? Gadyam. Question is clear? Okay. Yes. तथैव भवती पृच्छतु प्रश्नः। पिपठिषा तत्र सन् प्रत्ययः अस्ति। सन् प्रत्ययः कृत् प्रत्ययः नास्ति किल? अस्ति एव। अस्ति वा? अस्ति अस्ति। सर्वे सन् प्रत्ययाः अपि कृत् प्रत्ययः अपि वा? सनादि प्रत्ययः कृदन्तः। ओ तर्हि अत्र किं? बालकस्य खादिका आम्रस्य। अन्यत् उदाहरणं, खादिका is most likely placed to it, I think, or maybe the thing to it. I don't know. I think we have to look it up. अस्य प्रत्ययस्य कः अर्थः? खादिका इत्यस्य कः अर्थः? कोई पश्यन्तु कोऽपि। बालकस्य खादिका आम्रस्य. So most likely this could be either the thing to be eaten or the place where eating happens. One of the two. I'll have to look up. But this is खादन विषय तो अस्ति एव। प्रायः खादिका जानाति वा कोऽपि? एकवारं द्रक्ष्यामः। खादिका इत्यस्य
खादिका इति किमस्ति? फ्रैड् और पार्च्ड् ग्रेन् इति खादनमपि अस्ति, ईटिङ्ग् इति कार्यमपि अस्ति। Khadika na khadika. Khadika is eating. खादिका एव। I think then this Eating is इति the similar to khadanam, but there kashchana sukshma bhedah. Okay. That let's assume that and proceed. We'll come back and look at the subtle difference over here. Krat pratyantah khadika kasya amrasya vishayah amraphalam. Kah khadati atra karta kah balakah. तर्हि अत्रापि कृत् प्रत्ययान्तं पदं कश्चन कर्ता किंचित् कर्म अस्ति। तर्हि उभयप्राप्तो कर्मणि अस्य सूत्रस्य प्रसक्तिः भवितुम् अर्हति, किन्तु अत्र वार्तिकम् अस्ति किंचित्। एतद् वार्तिकं किं वदति? स्त्री प्रत्ययोः अकारयोः न अयं नियमः। अयं नियमः यत् पूर्वम् उक्तम् अस्ति सः नियमः अत्र मा प्रयुज्यतु इति। स्त्रियां तिन् इति अधिकार विहितयोः अकप्रत्यय अकार प्रत्ययोः क्रतोः योगे उभय प्राप्तो कर्मणि इति बोधितः कर्मणि एव षष्ठी भवति इति नियमः नास्ति इत्यर्थः। So this is negation of this rule. एवं च कर्तरि कर्मणि च षष्ठी भवति इति फलितम्। फलितम् इत्युक्ते रिजल्टेंट। So for both of them कर्तुः कर्मणः च षष्ठी भवति अत्र। किमर्थम्? अत्र अत्र स्पष्टीकृतमस्ति। अत्र कः पठितवती? स्मिता महोदय। नुल् प्रत्ययः अस्ति चेत् एवं भवति। न न न न तु नुल्, अत्र भिन्नमस्ति किञ्चित्। अग्रे पठतु स्मिता। नुल् एव। नुल् अस्ति वा अत्र? अक् प्रत्ययः श्रूयते। तर्हि नुल् आकारान्त प्रायः अत्र। सत्यं सत्यं। नुल् अस्ति वा न वा पृच्छामि द्रक्ष्यामि। खादकः खादिका इति भिन्नं खलु? खादिका इति नुल् स्त्रीलिङ्ग्। अत्र अक् प्रत्ययः श्रूयते, तर्हि अक् इत्युक्ते सर्वत्र नुल् इति अस्ति वा न वा न जानामि। द्रक्ष्यामः। अस्य कः अर्थः इति अवश्यं दृष्ट्वा वदामि। तर्हि अत्र स्मिता महोदय पठतु एकवारं, तदनन्तरं समापयामः। पठतु कृपया। युवि महोदय पठितवान् खलु? पठतु कृपया। गद्यस्य पीपठिषा सर्वस्य इत्यत्र पठने इच्छायाः कर्म गद्यं, पठनेच्छायाः कर्ता सर्वः। पीपठिषा इति कृत् प्रत्ययान्तः शब्दः। पीपठिषा इत्यत्र स्त्रियां तिन् इति अधिकारे विहितः अ इति प्रत्ययः श्रूयते, अतः कर्तरि कर्मणि च षष्ठी भवति गद्यस्य पीपठिषा सर्वस्य इत्यत्र। तर्हि अत्र स्त्रियां पीपठिषा इति स्त्रीलिङ्गपदं, तत्र कश्चन अप्रत्ययः अत्र दृश्यते, तस्मात् कारणात् अत्र अनेन वार्तिकेन कर्मणः कर्तुः च षष्ठी जाता इत्येव विषयः। अग्रिमम् अपि पठतु महोदय। बालस्य खादिका आम्रस्य इत्यत्र बालः कर्ता, आम्रः कर्म, खादिका इति कृदन्तः। खादिका इत्यत्र स्त्रियां तिन्न इति अधिकारे विहितः अक् प्रत्ययः श्रूयते, अतः कर्तरि कर्मणि च षष्ठी भवति बालकस्य खादिका आम्रस्य इति। तर्हि यथा पूर्वमस्ति तावदेव विषयः अत्रापि तावानेव विषयः, केवलं प्रत्ययस्य भेदः। पूर्वस्मिन् उदाहरणे अप्रत्ययः अस्ति, एतस्मिन् उदाहरणे अक प्रत्ययः अस्ति। तर्हि सः एव विषयः। उभय प्राप्तो कर्मणि इत्यस्य अपवादरूपेण एतद्वार्तिकं कार्यं करोति इत्येव विषयः। तर्हि समयः जातः, अत्र स्थगयामः। प्रश्नाः सन्ति चेत् अग्रिमायां कक्षायाम् अवश्यं चर्चयिष्यामः। तर्हि अन्तिमां प्रार्थनां करोतु कोऽपि कृपया। ॐ पूर्णमदः न श्रूयते शैलजा महोदय। आरम्भीकृतवती किन्तु अनन्तरं त्रुटिः जायते। पुनरेकवारम्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते
पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। हरि ओम नमः सर्वेभ्यः। हरि तर्हि ओम। अत्र धन्यवादः। स्थगयामि अत्र। धन्यवादः। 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 वदामः। धन्यवादः। धन्यवादः।